जगाची विठू माऊली तू माऊली माऊली तो मूर्ति विठलाची विठला

भंगाला जोड ताळची पयाची माऊली मूर्ती विठ्ठला माय बाबा विठू माऊली तू माऊली जदाची विठू माऊली तू माऊली जदाची माऊली मूर्ती लेकर आंची सेवा केली लिसतु आईी

कस पांग फेडू कस हो तरा जगी जगितो ओ वणिन जीव माधा सावने विठाई जल माय बापा जन्म भर पूजा तौला जन्म भरी पूजा तुझा पाउल मऊली तूटी विठ्ठला पुरुषसूक्तम् ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिम् विश्वतो हृत्वा अत्यतिष्टदशाङ्गुलम् पुरुषयवेदग् सर्वम् यद्भूतम् यच्च भव्यम् उतामृतत्वशेषानो यदन्ने नातिर्हति एतावानः महिमा अतो जायंश्च पुरुषः पादोश्च विश्वा त्रिपादस्यामृतम् दिवे त्रिपाधूर्द पुरुषः पादो स्वत् पुनः ततो विश्वं व्यक्रामतशाशनशनेऽभे तस्माद्विराडजयत विराजोऽधिपुरुषः स जातो अत्यरिश्चात्तश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्मता वसन्तो अस्यासि राज्यम् ग्रीष्म इद्म शरद्ध सप्ताशासनपरिधयस्त्रिसप्त समिधकृतः देवा यज्ञन्वतन्वानन् अवध्नन् पुरुषम् पशुम् तम् यज्ञम् प्रहरसि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा ज तस्माज्जज्ञात् पृषदाज्यम् पशौस्ताश्चक्रे वाजव्या आरण्यान्द्राम्याश्च ये तस्माज्जज्ञात्सर्वभूतः रुचसामानि तस्मादक्ष्वा अजायन्त एकेचोभयादतः गावो हजध् निरतस्मात् तस्माज्जाता अजावयः यत्पुरुषम् व्यदधुकतिधा व्यकल्पयन् मुखम् किमस्य को बाहू कावोरुपाद उच्यते ब्राह्मणोऽशमुखमासीद्बाहू राजन्यक्रुतः उरुदशयद्वयस्य पद्व्यागुंशोद्र अजायत चन्द्रमा मनसो जातः चक्षुः सूर्य अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षंसीष्णोजौ समवर्तत पद्ध्याम् भूमिर्दिश श्रोत्रात् तथा लोकमकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पार सर्वाणि रूपाणि विचित्यधीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहारः शक्रप्रविद्वानि प्रदिशस्तरस्त्र त्वमेव विद्वानमृत इव भवति नान् पन्था अयनाय विद्यते यज्ञानयज्ञमयजन्ददेवास्तानि धर्माणि प्रथमान्यासन् तेऽहनाकम् महिमान सचन्त यत्र पूर्वे ताध्या सन्ति देवाः अद्य संव्रोधः पृथवी रसा च विश्वकर्मण समवर्तदाधेय तस्य निर्गुण ईश्वर कसा असा वर निराकार निर्गुण ईश्वर कसा असा प्रगलासाविठेर उभयठेवि ले हात कटीवर उभय उभयठेवि हात कटीवर पुतळा चैतन्या Hey, hey, hey,